श्रीचक्रमध्ये वसन्ति भूतरक्षः पिशाचादिदुष्टान् हरन्ति श्रीकामकोट्यां ज्वलन्ति कामहीनैः सुगम्यां भजे देहि वाचम् इन्द्रादिमान्ये सुधन्ये ब्रह्मविष्मादिवन्द्ये गिरीन्द्रस्य कन्ये मान्यां न मन्ये त्वदन्यां मानिताङ्घ्रिं मुनीन्द्रैर्भजे मातरं त्वां कामाक्षि मातर्नमस्ते कामदानैकदक्षे स्थिते भक्तपक्षे कामाय कामप्रदात्री सिंहाधिरूढे नमस्ते साधुहृत्पद्मगूढे हताशेषमूढे रूढं हरत्वं गदं मे कण्ठशब्दं दृढं देहि वाग्वादिनि त्वं कल्याणदात्रीं जनित्रीं कञ्चपत्राभनेत्रां कलानाथवक्त्रां श्रीस्कन्दपुत्रां सुवस्त्रां सच्चरित्रां शिवे त्वां भजे देहि वाचं भक्त्या कृतं स्तोत्ररत्नं दीक्षितानन्तरामेण देवी प्रसादात् नित्यं पठेत् भक्तिपूर्वकम्